श्री स्वामी समर्थ श्रीस्वामीसमर्थ श्रीगणपत्यथर्वशिष्यम् हरि ओ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्मं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवत्तरात्तात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरात्तात् सर्वतमां पाहि पाहि समन्तात् त्वं वाग्मस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्त्वजायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातितः त्वं देहत्रयातितः त्वं कालत्रयातितः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो धायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्वं रुद्रस्वं मिन्द्रस्वम् अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मभूर्भुवा स्वरुं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वरः परतराः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराच्चान्तिरूपम् बिन्दुरत्तरूपं नादः सन्धानं संगृहीता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गणपते गन, नमः ॐमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तेर्भि भ्रानम् मूषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकम् रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपुजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतं च सृष्टिजादौ प्रकृते पुरुषात्परम् एवम् ध्यायति यो नित्यं स योगियोगिनां वरः नमो रातपते नमो गणपते नमः प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री श्रीवरदमुरते नमो नमः एतदथर्वशीर्षयोभिते स ब्रह्मभूयाय कल्पते स सर्वथा सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं ध्यानो दिवसकृतं पापं नाशयति प्रातर्धिया रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानोऽपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्यायनदेयं यो यदि मोहादशति स पापियान् भवति सहस्रावर्तनात् यं यं काममधिते तं तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मीभवति चतुर्थ्या मनश्रण जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्मद्यावर्णमविद्यात् न भिभेति कदाचनेति यो दुर्वाङ्कुरिर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टब्राह्माणान् सम्यग्ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानदा प्रतिमासन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वं विद्भवति स सर्वं विद्भवति यः एवं वेद इत्युपनिषत् ॐ शान्ति शान्ति शान्तिः शान्ति